తిరుపతిలోని జాతీయ సంస్కృత విశ్వవిద్యాలయం 5వ స్నాతకోత్సవం ఈ రోజు ఘనంగా జరిగింది. మహతి కళాక్షేత్రంలో జరిగిన స్నాతకోత్సవంలో ఐఐటి మద్రాస్ డైరెక్టర్ విద్యానాథన్ కామకోటి, ఛాన్సలర్ గోపాలస్వాములు పాల్గొన్నారు. వివిధ కోర్సులు పూర్తి చేసిన 524 మంది విద్యార్థులకు పట్టాలను ప్రదానం చేశారు. అలాగే 31 మంది విద్యార్థులకు బంగారు పథకాలతో పాటు పారితోషికాలను అందజేశారు. పట్టభద్రులు ఉన్నత స్థానాలను అధిరోహించాలని ప్రముఖులు అభిప్రాయపడ్డారు. Sri Sridharacharya award gold medal. Dr. M. Ananta Sainam Again cash prize of ₹5,000 and university gold medal. Son of N. Soumya Narayan and Srimati Bhagavi and university gold medal. Paramendra Kash. Next. Gold medal and university gold medal. Srimati Surimala, daughter of Surimala Sri Ramamurthy and Surimala Kumari. All Shastras, Kulabhati Swarna Padaka. Next. Bandar Nagasai Kalyan. सम्मानमपि जायमानं वर्तते। हस्ताभ्यां ये च अस्माकं विश्वविद्यालयस्य समागताः इति महान् सन्तोषः अनुभूयते। Ramakrishna and Srimati Lakshmi Kumari cash prize of ₹50. Son of Vrindavan Das and Nalini Priya Das, Acharya Vedabhashan, Akyala Vishweshwar. धन्यवादं च निवेदयामि। शिक्षायां वा सेवायां वा सदैव सफला स्युः विद्यालयस्य राष्ट्रस्य यशः वर्धयन्तु इति मम हार्दिकी कामना। अद्य अस्माकं मुख्यातिथिः प्रोफेसर् वी कामकोटि महोदयः चेन्नैनगरस्य भारतीयप्रौद्योगिकसंस्थायाः निर्देशकः। तं प्रति मम विशेषधन्यवादाः। सः विज्ञानविशारदः अस्ति। तेन शक्तिनाम्ना भारतस्य प्रथमस्वदेशीय सूक्ष्मप्रक्रिया मैक्रोप्रोसेसर् निर्मितः। सः कृत्रिमबुद्धिमत्ताकेन्द्रस्य अध्यक्षः अपि अस्ति। सः संस्कृतविद्वान् अपि अस्ति। भारतीयज्ञानपरम्परायां तस्य गाढा रुचिः अस्ति। अस्माकं विश्वविद्यालयः अपि भारतीयज्ञानपरम्परायां तथा कृत्रिमबुद्धौ योगदानं कर्तुम् इच्छति। अतः अस्य दीक्षान्तसमारोहस्य कृते सः अत्युत्तमः मुख्यातिथिः अस्ति। तस्य सादरं स्वागतं करोमि। दीक्षान्तसमारोहः अस्माकं कृते गतवर्षस्य कार्याणि अवलोकयितुं समयः अस्ति। अस्माभिः कियत् कार्यं कृतं, कथम् अग्रे गन्तव्यमिति क्रमस्य आयोजनम् आसीत्। अत्र विज्ञानस्य, नीतिशास्त्रस्य, भारतीयज्ञानपरम्परायाः च एकत्रीकरणाय राष्ट्रीयमञ्चः प्रदत्तः। अस्मिन् कार्यक्रमे सार्वजनिकसंस्थाः, प्रमुखवैज्ञानिकसंस्थानि च भागं गृहीतवन्तः। अनेन आधुनिकविज्ञानस्य प्रगतिः भारतस्य प्राचीनज्ञानेन सह समन्विता अभवत्। अस्मिन् सम्मेलने प्रायशः